ॐ श्रीगणेशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते हस्ते, महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते प्रदे देवी क्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणि परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्तीते जगन्मातः महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकम् स्तोत्रम् यः पठेत भक्तिमान् नरः सर्वसिद्धिम् वाप्नोति राज्यम् प्राप्नोति सर्वदा एककाले पठे नित्यम् महापापविनाशनम् द्विकालम् यः पठे नित्यम् धन धान्य त्रिकालम् यः पठे नित्यम् महाशत्रुविनाशनम् महालक्ष्मीर्भवे नित्यम् प्रसन्ना वरदाशुभा इतिन्द्रिकृत श्रीमहालक्ष्म्यष्टकस्तवः सम्पूर्णः ॐ स्वामी समर्थ श्री स्वामी समर्थ